नमो नमः सर्वेभ्यः। नमो नमः सर्वेभ्यः। ध्वनि गच्छति मम? नमो नमः। हाँ महोदय, नमो नमः। तर्हि वयं महोदय जी नमो नमः। महोदय जी नमो नमः। सर्वेभ्यः नमो नमः। स्वागतमस्ति सर्वेषामपि। नमो नमः। दृश्यते तत्र? दृश्यते। एक निमेष स्वीकरोमि अहम्। भवतां सर्वेषामपि द्वितीयस्तरीयसंस्कृतभाषाशिक्षणस्य सद्यस्ककक्षायां हार्दं स्वागतमस्ति। सरस्वती वंदनां कृत्वा आरम्भं कुर्मः। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापः। शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। तर्हि गतदिवसे वयं यत् पठितवन्तः तस्य किञ्चित् एकवारं स्मरणं कृत्वा अनन्तरम् अग्रे चलामः। गतदिवसे वयं वर्णानां समूहः पठितवन्तः। नाम वर्णानां समूहः आवलिः भवति वर्णमाला। तत्र वर्णस्य द्वौ भेदौ भवतः। एकः स्वराः, द्वितीयः व्यञ्जनानि। स्वयं राजन्ते इति स्वराः। यः स्वयमेव यस्य उच्चारणं भवति सः स्वरः भवति। यः स्वराणां सहायता येषां वर्णानां स्वराणां सहायतया उच्चारणं भवति सः भवति तत् भवति व्यञ्जनं। व्यञ्जते एभिरिति व्यञ्जनानि। स्वराणां संख्या 13 अस्ति। आ इ उ रि रि लृ ए ऐ उ औ एते स्वराः सन्ति। अङ् अः यथा हिन्द्याम् आगच्छति संस्कृतभाषायाः वर्णमालायां तत्र अङ् अः इति नागच्छति। सः पृथक् रूपेण व्यञ्जनस्य भेदः अयोग्वाः भवति तत्र आगच्छति। अनन्तरम् अत्र स्वरव्यञ्जनयोः मध्ये ह्रस्वाः स्वराः दीर्घाः स्वराः भवन्ति। एकः भेदः प्लुतस्वरः अपि भवति, अग्रे मिलिष्यति। वर्गीयाणि व्यञ्जनानि, अवर्गीयाणि व्यञ्जनानि। वर्गीयाणि पञ्चवर्गाणां 25 व्यञ्जनानि भवन्ति। अवर्गीयाणि 8। अन्तस्थाः 4, ऊष्माणः 4। स्वराः ह्रस्वस्वराः कति सन्ति? कति ह्रस्वस्वराः सन्ति? पंच। सम्यक्। आ इ उ रि लृ एते 5 ह्रस्वस्वराः सन्ति। अनन्तरम् 8 दीर्घस्वराः भवन्ति। नाम लृ इति त्यक्त्वा आ इ उ रि अनन्तरम् ए ऐ ओ औ। अत्र क्रमः
वर्णमालायां संस्कृतवर्णमालानुसारं पश्यामः चेत् ए ओ ऐ औ एते अष्टदीर्घस्वराः भवन्ति। व्यञ्जनानि त्रयस्त्रिंशत् व्यञ्जनानि भवन्ति आहत्य पञ्चविंशतिः वर्गीयाणि अनन्तरम् अष्ट अवर्गीयाणि न तर्हि पञ्चविंशतिः अष्ट त्रयस्त्रिंशत् अभवन्। इतोपि चत्वारः भेदाः अयोगवाहस्य भवति। कवर्गीयः कवर्गः चवर्गः टवर्गः तवर्गः पवर्गः। कवर्गस्य नाम का ख ग घ ङ पंचवर्णाः चवर्गः च छ ज झ ञ टवर्गः ट ठ ड ढ ण तवर्गः त थ द ध न पवर्गः प फ ब भ म। एते पंचवर्णाः नाम आहत्य पंचवर्गाणां पंचवर्णाः आहत्य योगं कृत्वा पञ्चविंशतिः भवन्ति। अनन्तरम् अवर्गीयवर्णेषु अन्तस्थाः चत्वारः य व र ल। यत् नाम इदानीं यत् पठन्ति भवन्तः यत् या कापि परीक्षा भविष्यति संस्कृतस्य तत्र मूलम् अस्ति एतत् सर्वं न। ये सब मूल है किसी भी संस्कृत परीक्षा का। कोई भी परीक्षा दे टेट टेस्टेड या फिर अन्य यूजीसी टीजीटी पीजीटी डीएसएसएसबी कोई भी परीक्षा देते हैं सब में ये सब मूल है। इन सबसे प्रश्न आने ही आने। अन्तस्थाः चत्वारः यावाराला प्रश्नः आगन्तुं शक्नोति कति अन्तस्थाः वर्णाः भवन्ति तर्हि उत्तरं भविष्यति चत्वारः। ते के भिन्नता तो यावाराला एते भवन्ति अन्यत् यत् किमपि अस्ति ते न सन्ति। शल ऊष्माणः शल् प्रत्याहारस्य अन्तर्गताः ये वर्णाः आगच्छन्ति ते ऊष्मसंज्ञकाः वर्णाः भवन्ति। स ष स ह। अयोगवाहाः चत्वारः भवन्ति। अनुस्वारः नाम यत्र यथा कं कं खं इत्यादिकं। विसर्गः रामः अत्र पश्यामः चेत् अयोगवाहाः जिह्वामूलीय उपध्मानीय अन्तस्थाः ऊष्माणः अत्र विसर्गः अस्ति। जिह्वामूलीयः कखाभ्यां विसर्ग ततः परं यदि ततः पूर्वं विसर्गः आगच्छति कखाभ्यां तः पूर्वं तदा जिह्वामूलीयः भवति उपध्मानीय पफाभ्याम्। इतोपि संयुक्त वर्णानां पुनः नाम वक्तव्यस्य आवश्यकता नास्ति। भवन्तः ये पीडीएफ प्रेषितवान् अस्मि नाम 5 निमेष एव भवति। किञ्चित् स्मरणाय वयं यावत् पठितवन्तः ततः अधुना अग्रे चलिष्यामः। एकवारं सर्वेपि माहेश्वरसूत्राणां स्मरणं कर्तुं शक्नुवन्ति। स्मरणं कुर्वन्तु। ऐ उड रील् ऋक् इ ऊङ् ऐ औच् हय वरट् लण् यमङ्गळनं झभैन् घढ धस् जब गड दस् खफ छठथ चटतौ कपै शशर् हल्। एते 14 एतानि माहेश्वरसूत्राणि सन्ति। नाम एतानि सूत्राणि स्वीकृत्यैव वर्णमाला संस्कृत वर्णमाला अभवत्। प्रश्नः यदि कस्यापि अस्ति चेत् अन्ते मध्ये न। वर्णोच्चारण स्थानम् अकुः विसर्जनीयानां कण्ठः। अ पु इत्यनेन कवर्गः क ख ग घ ङ ह विसर्ग न एतेषां वर्णानाम् उच्चारणस्थानं कण्ठः भवति अथवा कण्ठेन भवति। अतः अकुः विसर्जनीयानां कण्ठः। इचु यशानां तालुः इ ह्रस्व दीर्घ प्लुत यत् किमपि भेदं भवतु इत्यस्य चु इत्यनेन च छ ज झ ञ चु च वर्गः। य यकारः तथा श नाम बहवः वदन्ति सपेरा वाला सा सल्जम वाला सा न तथा न तालव्य शकारः। मूलरूपेण वदन्ति तालव्यस्य अपि आवश्यकता नास्ति। शकारः इचु यशानां तालुः। ऋटुरसाणां मूर्धा रि इत्यनेन ह्रस्वरिकारः दीर्घरिकारः भवति अथवा प्लुक्। तु ऋकारस्य टु इत्यनेन टवर्गः ट ठ ड ढ ण र पुनश्च रकारः षकारश्च ष
श। जीभ को ऐसे ऊपर की ओर करके बोलेंगे, अपने आप मूर्धन्य ध्वनि निकलेगी। श श श। म्यूट कृत्वा सर्वेपि अभ्यासं कर्तुं शक्नुवन्ति। ऋटुरसाणां मूर्धा, ऋतुलसानां दन्ताः। लिकारस्य तु इत्यनेन तकारः तवर्गः त थ द ध न। एतेषां वर्णानां पुनः लकारः सकारश्च। एतेषां सर्वेषामपि वर्णानाम् उच्चारणस्थानं भवति दन्तः। नाम दन्ताभ्याम् दन्तैः उच्चारणं भवति। येषां मुखे दन्ताः न सन्ति ते उच्चारणं कर्तुं न शक्नुवन्ति। अतः नाम आवश्यकं भवति दन्तानाम् आवश्यकता भवति दन्तभ्य वर्णानाम् उच्चारणाय। लृ तु तवर्गः त थ द ध न ल लकारः तथा च स सकारः। एतेषां वर्णानाम् उच्चारणस्थानं किमस्ति? दन्ताः। ग्रामे पश्यन्तु, ये वृद्धजनाः भवन्ति अथवा युवः अपि भवति, यदि तस्य दन्ताः न सन्ति तर्हि किं भवति? नाम सः एतेषां वर्णानाम् उच्चारणं कर्तुं न शक्नोति। गत्वा पृच्छतु, तथा दादा न भविष्यति। पकारस्य उच्चारणं करिष्यति, टकारस्य करिष्यति, चकार चवर्गस्य अथवा कवर्गस्य अन्य वर्गाणाम् उच्चारणं भविष्यति, किन्तु दन्तभ्य वर्णाः ये सन्ति एतेषाम् उच्चारणं कर्तुं न शक्नोति। तर्हि लृतुलसानां दन्ताः। लृ त थ द ध न ल स। भववदन् सपेरा वाला स तु तथैव अस्ति। अत्र दन्तभ्य स वदति चेत् सपेरा वाला स न, दन्तभ्य स। यदि सम्यक् जिह्वा स्पर्शं करोति दन्ताना नाम दन्तैः, तदा तु साक्षात् ध्वनिः आगच्छति। अतः आवश्यकता एव नास्ति तत्र। अग्रे अस्ति उपूपद्मानीयानाम् ओष्ठौ। अत्र पश्यन्तु, दन्ताः किमर्थं? दन्ताः यतोहि एकः दन्तः न भवति, द्वात्रिंशत् दन्ताः भवन्ति न। एक दांत नहीं होता है, 32 दांत होते हैं। अतः दन्ताः न। उपरि मूर्धा एका एव, तालुः एका एव, कण्ठः एका एव, अतः एकवचने। अत्र बहुवचने ओष्ठौ, यतोहि ओष्ठद्वयं भवति न। उपरि यः ओष्ठः भवति सः ओष्ठः उच्यते, अधः यः अस्ति सः अधरोष्ठः। तर्हि उपूपद्मानीयानाम् ओष्ठौ। उ इत्यनेन उकारः नाम उ ह्रस्वः भवतु अथवा दीर्घः भवतु, प्लुत अपि भवितुं शक्नोति। तर्हि उकारः उपु। अत्र किमस्ति? संधिः अभवत्। उ और उपध्मानी इन दोनों में संधि हो गई, तो तर्हि किम् अभवत्? उपु न। तर्हि पु इत्यनेन पवर्गः। पवर्गः कः? प फ ब भ म। एते पञ्चवर्णाः पवर्गे आगच्छन्ति। पुनः एक बारं पश्यन्तु, प फ ब भ म। एते पञ्चवर्णाः। अनन्तरम् आगच्छति उपद्मानीयः। तर्हि उपद्मानीयः कः? नाम अर्धविसर्गः। यदि क ख इत्यस्य पूर्वं विसर्गः आगच्छति, यथा रामः नाम रामः खादति, यतोहि खकारस्य पूर्वं विसर्गः, अतः अर्धविसर्गः तत्र जिह्वामूलीयः भवति। तथैव उपध्मानीयः, यत्र प फ इत्यस्य पूर्वं, प फ के पहले यदि विसर्ग होगा तो उन विसर्गों के स्थान पर अर्ध विसर्ग का उच्चारण करेंगे, पूर्ण विसर्ग का उच्चारण नहीं होगा। कथम? नाम यथा रामः पठति न। तर्हि रामः पठति अस्ति, सामान्यं तु भवति रामः पठति, किन्तु एवम् उच्चारणं न करणीयम्। अत्र भविष्यति राम पठति, राम पठति, राम खादति, राम खादति न। मन्ये सर्वेपि ज्ञातवन्तः सर्वेपि।
तस्य पूर्वम्। आं महोदय। अस्तु, अत्र पश्यन्तु ओष्ठौ न, उपरि यः अस्ति ओष्ठः, अधः अस्ति अधरोष्ठ, अधः नीचे, अधर ओष्ठः, अधरोष्ठ, इसीलिए इसको अधरोष्ठ कहते हैं, नीचे वाले को, ठीक, ऊपर वालों के नहीं, ऊपर वाला तो ओष्ठी है। अन्यत् यदि किमपि नाम अस्ति चेत् न जानामि, केवलम् एतावत्। उपपद्मानीया नाम ओष्ठौ। अब जिनके ओठ नहीं है वो इन वर्णों का उच्चारण नहीं कर सकते हैं। उ, पकार, प, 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 भ, म, उपपद्मानी अर्थात विसर्ग के पूर्व अर्ध विसर्ग का उच्चारण। अग्रे अस्ति एदैतोः कण्ठतालु। यदि भवतां स्मरणे अस्ति चेत् एत ऐत, अत्र एत ऐत अनन्तरं द्विवचनम् एदैतोः, तर्हि कण्ठतालु। कण्ठस्य कोऽपि वक्तुं शक्नोति कण्ठवर्णाः के सन्ति? कण्ठवर्णाः कस्यापि स्मरणे अस्ति? विसर्जनीयानां कण्ठः। अकुः विसर्जनीयानां कण्ठः, सम्यक्। अग्रे विक्रांत जी, तालुवर्णः, तालुवर्णस्य उच्चारणस्थानं किम्? शोभन, उत्तमम्। आम्, इचु यशानां तालु। अकुः विसर्जनीयानां कण्ठः एतेषां वर्णानां कण्ठः उच्चारणस्थानमस्ति, इचु यशानां तालु एतेषां वर्णानां तालुस्थानमस्ति। ए ऐ मध्ये किमस्ति? द्वयोः मेलनम् अस्ति, योगः, आ प्लस इ न इति मिलित्वा भवति ए ऐ न। ह्रस्व दीर्घानुसारम् अत्र भेदः भवति ए ऐ। तर्हि तदर्थम् अत्र अस्ति एदैतोः कण्ठतालुः, यतोहि अत्र कण्ठः अपि अस्ति, इतोपि तालुः अपि अस्ति न, अतः एदैतोः कण्ठतालु ए ऐ। एत ऐत, एत ऐत एतदर्थम् अस्ति यतोहि एतस्य केवलम् ए तथा च केवलम् ऐ द्वयोः वर्णयोः उच्चारणस्थानं कण्ठतालु भवति। तथैव आ उ न, अत्र किमस्ति? कण्ठौष्ठम्, कण्ठ तर्हि ओष्ठम्, ओष्ठवर्णाः के? महोदय भवान् ध्वनिः सम्यक् नागच्छति। मम ध्वनिः सम्यक् नागच्छति अथवा भवतां नेटवर्क समस्या भी भवितुं शक्नोति, किसी की नेटवर्क समस्या के कारण भी हो सकता है कि ना है। इधर से तो अंतर्जालीय समस्या वर्तते। मम मेरे मेरे अंतरजाल में समस्या है विक्रांत जी, या सही जा रही है मेरी आवाज? हाँ, तर्हि अन्येषां नेटवर्क समस्या स्यात्, मम सम्यक् अस्ति। अत्र तु हाँ, कृपया अन्य म्यूट कुर्वन्तु इदानीम्। अत्र तु सम्यक् रूपेण आगच्छति। अस्तु, हाँ, तर्हि ओदौतोः कण्ठतालुः नाम ओकारस्य तथा च औकारस्य उच्चारणस्थानं किं भवति? कण्ठः तालुश्च। एक निमेष अहं स्वीकरोमि, तिष्ठन्तु। मुझे आवाज नहीं आ रही।
क्षम्यतां। तर्हि उकारस्य तथा च औकारः, उकारः औकारः नाम ओ और औ का उच्चारण स्थान कंठोष्ठम, कंठ और ओष्ठ होता है। किमर्थम? यतोहि ओदौ तोः कंठौष्ठम, ओत तथा च औत द्वयोः वर्णयोः कंठौष्ठम उच्चारण स्थानं भवति। अग्रे अस्ति वकारस्य दन्तौष्ठम, वकारः अस्ति अत्र दन्ताः, दन्तानामपि सहायता भवति, ओष्ठानामपि। वदन्तु व व व, ओष्ठ की भी सहायता हो रही है और जिह्वा भी स्पर्श कर रही, दांत भी की भी सहायता हो रही। तर्हि वकारस्य दन्तौष्ठम, दन्तानां सहायता भवति तथा च ओष्ठयोः। अग्रे अस्ति नासिकानुस्वारस्य, अनुस्वारः नाम विसर्गस्य तु वयं पठितवन्तः, अकुः विसर्जनीयानां कण्ठः न, विसर्गाणां कण्ठ उच्चारणं भवति। अनुस्वारीयवर्णानां कः? इतोपि जिह्वामूलस्य नाम भवितुं शक्नोति कण्ठः एव। तदनन्तरम् उपध्मानीयवर्णानाम् उच्चारणस्थानं किम्? ओष्ठः, ओष्ठौ। तर्हि अवशिष्टं किम् अभवत्? अनुस्वारः, अनुस्वारवर्णः। अनुस्वारः इत्युक्ते कङ् खङ् गङ् चङ् टम्, एतेषां वर्ण हिन्द्यां यथा भवति अङ्। तर्हि नासिकानुस्वारस्य, नासिका भवति, एतेषां वर्णानाम् उच्चारणस्थानं नासिका, नाम नासिकया उच्चारणं भवति। एवं कृत्वा द्रष्टुं शक्नुवन्ति। न अत्र घर्षणं भवति, नाम नासिकानां सहायतया उच्चारणं भवति। पुनश्च अग्रे अस्ति यमङ्गडनानां नासिका च, नाम ञ म ङ ण न, एतेषां वर्णानाम् उच्चारणस्थानं किं भवति? नासिका। नासिका। च किमर्थम् अस्ति? और यतोहि एतेषां प्रायः पंचमः वर्णः अस्ति। अयं सर्वेषां वर्गीय व्यंजनानां, सभी वर्गीय व्यंजनों का पांचवा वर्ण है ये। अंगा, ञ, ण, न और म, ये पांच वर्ण हो गए। पांच ही सभी के क वर्गस्य ङ, च वर्गस्य ञ, ट वर्गस्य ण, त वर्गस्य न, प वर्गस्य म, एतेषां वर्णानाम् उच्चारणस्थानं नासिकया अपि भवति, नाम नासिकानां सहायतया अपि उच्चारणं भवति। च इसलिए बोले हैं कि अभी तो अकु विसर्जनीयानां कंठः, इचुयशानां तालु, ऋटुरसानां मूर्धाल्, ऋतुलसानां दन्ताः, उपपद्मानीयानां ओष्ठौ, तब वहां भी इन सब के माध्यम से भी उच्चारण होता है, किंतु करें और नासिका के द्वारा भी इनका उच्चारण स्थान होता है। अवगतवन्तः सर्वे भी? गुरुजी मम एक प्रश्न अस्ति कि अगर प्रश्न पत्र में अगर आए कि म का उच्चारण कहाँ से होता है, तो हम दोनों जगह से लिखेंगे, जो ऊपर भी लिखे हुए हैं और नासिका से भी यदि लिखेंगे। यदि यदि तत्र विकल्पः अस्ति सर्वप्रथमं कः? ओष्ठौ न, तर्हि प्रथमं विकल्पम् उपरि। तदनन्तरं यदि तत्र विकल्पद्वयम् अस्ति, यत् ओष्ठौ नासिका च, एक विकल्प जब जी आपको मिलता है ओष्ठ और नासिका दोनों, तब आप दोनों करेंगे, नहीं तो पहला विकल्प जो है ओष्ठ ना, या जो भी जिन वर्णों का है प्रथम पर हम उस पे जाएंगे। ये इसीलिए बोले नासिका च, और नासिका के द्वारा भी होता, तो पूर्व जो पहले हैं उनको प्राथमिकता पहले देंगे। अभिदानीम् आगच्छामः पदविषये न, पदद्वयं भवति। अत्र ये व्याकरणं पठितवन्तः ते मन्ये जानन्ति, सुप्तिगन्तं पदम् इति भवति। सुबन्तं तिगन्तं च पदसंज्ञं स्यात्। सुबन्तं तिगन्तं किमस्ति? सुबन्तं नाम सुप अन्तं, अत्र सन्धिः अभवत्, अतः पकारस्य बकारः अभवत्, अतः एव अत्र अभवत् सुबन्तं। तर्हि सुप येषाम् अन्ते अस्ति
तादृशानि शब्दरूपाणि सुबन्ति इत्युक्ते शब्दरूप यथा रामः श्यामः मोहनः इतोपि विद्यालयः चषकः चमसः दूरवाणी इत्यादिकं सर्वं सुबन्ते आगच्छति तिङन्तम् अनन्तरम् अस्ति तिङन्तं तिङ् प्रत्ययः येषाम् अन्ते अस्ति न सुप प्रत्ययानां संख्या 21 अस्ति अग्रे पठिष्यामः तिङ् प्रत्ययानाम् 18 येषाम् अन्ते ये एते प्रत्ययाः भवन्ति तिङ् जिसके नाम जहाँ पर अंत में होगा वह तिङन्त होता है ते नाम किम क्रिया अथवा धातु रूपाणी इन्हीं को क्रिया वर्ब ना या धातु रूप कहते हैं वर्ब जिसकी सहायता से जो कार्य कर रहे हैं वाक्यानां मध्ये प्रयोगः भवति येषाम् अन्तेषु प्रत्ययाः ते सुबन्ताः यथा रामः बालकः विद्यालयः दूरवाणी दूरवाणी इत्यादिकमपि सुबन्ते एव आगच्छति येषाम् अन्ते तिङ् प्रत्ययाः भवन्ति ते तिङन्ताः यथा भवति पचति गच्छति खादति पिबति ये सब क्या है क्रियापद हैं तो तिङन्त मतलब क्रियापद या क्रिया या फिर धातु रूप में पढ़ते हैं ना भू धातु भवति भवतः भवन्ति भवसे भवतः पठत् गम धातु गच्छति गच्छतः गच्छन्ति लट् लकार से एवं पच धातु पचति पचतः पचन्ति खाद धातु खादति खादतः खादन्ति एवं एते तिङन्ताः सन्ति पद पुरुष वचनानुसारं तिङ् प्रत्ययाः 28 भवन्ति अग्रे मन्ये जी आवाज कट कट के आ रहा है। एवं अस्ति वा विक्रांत जी आगच्छति महोदय। जिनकी आवाज कट के आ रही है उनकी स्वयं की भी नेटवर्क की समस्या हो सकती है वह देख लें अपने में कितना नेटवर्क क्या कैसे चल रहा है। अन्तर्जालीय समस्या वर्तते महोदय। हाँ अंतर संप्रति सर्वत्र अंतर्जालीय समस्या भवति नाम दिनद्वय पूर्वं एकस्य महोदयस्य आसीत् प्री PhD वाइवा तत्र 3 जनाः वाईफाई दत्तवन्तः कस्यापि न चलत् मध्ये मध्ये कर्तनं भवति स्म तर्हि सम्प्रति 5G चलति तथापि तर्हि समस्या भवितुं शक्नोति मध्ये मध्ये ममापि अथवा भवताम् अतः किञ्चित् नेटवर्क मध्ये उपविशन्तु मध्ये यदि भवति किञ्चित् समयान् क्षणानन्तरं तु आगमिष्यति एव द्वितीयम् अहम् अस्य रिकार्डिङ्ग् कृत्वा स्थापयामि यूट्यूब् मध्ये न तर्हि भवन्तः तत्रापि द्रष्टुं शक्नुवन्ति। अहं दृष्टवान् महोदय। तर्हि महोदयस्य आसीत् प्री PhD तत्र लैव् चलति ये इच्छन्ति ते अनन्तरं द्रष्टुं शक्नुवन्ति। तत्र पदपुरुषवचनानुसारं तिङ् प्रत्ययः 28 भवन्ति तस्य भेदद्वयं भवति भेदद्वयं नाम वदामि एक निमेष भवतु परस्मैपदं यथा तिप् तस् झि प्रथमपुरुषस्य एकवचनं द्विवचनं बहुवचनं तिप् तस् झि मध्यमपुरुषस्य सिप् थस् थ उत्तमपुरुषस्य मिप् वस् मस् एते परस्मैपद पदस्य रूप नाम प्रत्ययाः सन्ति परस्मैपदी जितनी धातुएं हैं उनके रूप इन सब से चलते हैं तिप तस झी सिप थस था मिप वस मस जैसे पठती इसमें तिप प्रत्यय है पठतः तस सकार का लोप हो करके विसर्ग हो जाता है पठतः और झी झूनतः एक सूत्र है जो झकार को अंत आदेश कर देता है तो पठंती न पठती पठता पठंती न त न सिप पठसी पठथः थस पठथ पठामि मिप् पकारस्य लोपः भवति पठावः सकारस्य पुनः यथा तकारस्य भवत् विसर्गः पुनः तत्रापि विसर्गः तर्हि पठामि पठाव पठामः एवं प्रकार आत्मने द्वितीयमस्ति आत्मनेपदम् आत्मनेपदं
इत्यस्यापि ता आतां झ थास् आथां ध्वम् इट् वहिङ् महिङ् मन्ये इट् वहिङ् अत्र किञ्चित् सन्देहः अस्ति, एकवारं द्रष्टव्यं भविष्यति। इट् वहि महिङ् अस्ति सम्भवतः इति मम यथा स्मरणे आगच्छति, एकवारं दृष्ट्वा वदिष्यामि। तर्हि अत्र ता आतां झ थास् आथां ध्वम् इट् वहि महिङ्। जी कट कट की आवाज आ रही है। एवम् अस्ति वा? आवाज बराबर आ रही है। आपके यहाँ पे इंटरनेट देखिए, आप सम्यक् रूपेण आगच्छति। अस्तु, अग्रे चलामः। नाम इदानीं तु दृष्टवन्तः यस्य भेदद्वयम्, अर्थात प्रत्यंग प्रत्ययानाम अर्थात क्रियापदों के दो भेद होते हैं, परस्मै पद और आत्मनेपद। मुख्य रूप से उनके जो है 18 प्रत्यय होते हैं ना। एते परस्मै पद, ये परस्मै पद में चलते हैं, जैसे पठत पठता पठन्त पठति पठथाः पठत पठामि पठावः पठामः। आत्मनेपदे यथा नाम पठते पठेते पठन्ते न पठसे पठे नाम एवं प्रकारेण भवति। अग्रे वयं पठिष्यामः एतस्मिन् विषये। धातवः त्रिधा। अब अत्र केवलं द्विधा भेदः अस्ति, यतोहि एकं भवति उभयपदी, यस्मिन् परस्मैपदी अपि भवति अर्थात् आत्मनेपदी अपि, अतः अत्र भेदत्रयं भवति। पठति लिखति खादति इत्यादयः नित्यं परस्मैपदिनः भवन्ति। पठति लिखति खादति जो सामान्य प्रकार हैं, यथा अत्र पश्यन्तु तिप् तस्जे सिप् तस्था मिप् वस्मस् इत्यादिकम्, एते परस्मैपदी धातुना प्रत्ययाः सन्ति, अतः पठति पठता पठन्ति एवं प्रकारेण। तर्हि अत्र अभवत् किं, नित्य परस्मैपदिनः एते सन्ति। अत्र भेदः नाम न भवति, केवल और केवल ये परस्मैपदी में ही रूप चलते हैं, आत्मनेपदी में नहीं। इत्युक्ते पठते लिखते खादते इत्यादीनि रूपाणि न सम्भवन्ति। अग्रे अस्ति वन्दते, वन्द धातुः वन्दते, सेव धातुः सेवते, भाष धातुः भाषते इत्यादयः नित्यम् आत्मनेपदिनः, नाम केवलम् आत्मनेपदी मध्ये एव एते सम्भवन्ति। वन्दते सेवते भाषते न, यथा एकः बाध धातुः बाधते। एका कथा अस्ति, एकवारं राजा भोजः मार्गे गच्छन् आसीत्। प्रसिद्धम् एव अस्ति यत् भोज राजा राज्ञः भोजस्य काले संस्कृतं व्यवहाररूपेण भाषा आसीत्, प्रायः सर्वे जानन्ति स्म, वदन्ति स्म, पंडिताः विद्वांसः आसन्। तर्हि एकः भारवाहकः नाम एक गठरी उठा करके एक आदमी लेके जा रहा। तदा राजा पृष्टवान किम भारः बाधति, क्या भार आपको बाधित कर रहा है, कष्ट दे रहा है। किंतु बाध धातु भवति आत्मनेपदिनः, नित्यम नित्य आत्मनेपदी की धातु है बाध धातु, तो उसका बाधति जैसे पठति का पठते नहीं होगा ना, उसी प्रकार से बाधते का बाधति नहीं होगा। तदा सह उत्तरं दत्तवान, भारवाहकः यः आसीत् ना, भार ढोने वाला जो था, भारम न बाधते राजन, हे राजन भारम न बाधते, मेरे ऊपर भार जो है वह नहीं बाधित कर रहा है। यथा बाधति बाधते, जितना आपका ये बाधति कह रहे हैं ये मुझे बाधित कर रहा है, ये कष्ट दे रहा है। हाँ, कस्यापि देशस्य राजा यः संस्कृतानुरागी अस्ति एवं अस्ति, तथापि सः बाधति इति वदति। नाम एवं प्रकारेण तत्र जनानां सामान्य जनाः अपि संस्कृतं जानन्ति स्म, सम्यक् शुद्धं संस्कृतं जानन्ति स्म। तर्हि वन्द शेव भाष इत्यादिकम् एध बाध एते नित्यम् आत्मनेपदिनः भवन्ति। इत्युक्ते वन्दति सेवति भाषति इत्यादीनि रूपाणि न सम्भवन्ति। अग्रे अस्ति कानिचन धातवः, कश्चन
काश्चन धातवः सन्ति यासाम् उच्चारणम् यासां तत्र वर्णनम् आत्मनेपदिनः अपि भवति परस्मैपदिनः अपि भवति। कथं? यथा क्री धातुः अस्ति, करोति कुरुते द्वयमपि रूपं चलति। करोति इति अभवत् परस्मैपदिनः, कुरुते आत्मनेपदे। याचति, याचति मांगता है न, तर्हि परस्मैपदिनः रूपमस्ति याचति। याचते आत्मनेपदी। तथैव पचति पचते, जानाति जानीते, एवमेव रूपाणि सन्ति। इत्यादिकं ते नित्यम् आत्मनेपदिनः अपि सन्ति परस्मैपदिनः अपि सन्ति, नाम नित्यम्। अतः तृतीयः भेदः कामस्ति? उभयं परस्मैपदी भी और आत्मनेपदी भी। तो उभयपदी धातु, एक परस्मैपदी, दूसरा आत्मनेपदी, तीसरा उभयपदी, जिसमें दोनों हैं, परस्मैपद भी और आत्मनेपदी भी। ज्ञातवन्तः सर्वेपि? महोदय। अस्तु। आम गुरु। अग्रे अस्ति, पूर्वं तु अहं नाम तिङन्तविषये इतोपि सुबन्तविषये न उक्तवान् आसम्। तर्हि सुबन्ताः के शब्दाः न, सुबन्ताः शब्दाः, सुबन्त है सुप जिसके अंत में है वो है सुबंत। तब अब सुबंत के विषय में चर्चा हो रही है, अब होगी न। तरी सुबंताः, सुप जिसके अंत में है, सुप प्रत्यय है 21। ठीक, देखते हैं यदि आगे मिल जाता है तो दिखा देंगे, नहीं है एक बार देख लेते हैं। पश्यामि नास्ति, इसको जोड़ने की आवश्यकता है। चलिए आगे, हो सकता है द्वितीय दिन में मिले, नहीं होगा तो किसी दिन बता देंगे। तरी सुबंताः, सुप जिसके अंत में है, एतादृशाः 7 विभक्तियां होती हैं और 3 वचन होते हैं ना। सप्त विभक्तयः भवन्ति, 3 वचनानि। तर्हि 7 गुणकं 3 एकविंशतिः, नाम 21 प्रत्ययाः भवन्ति सुबन्तानां। कथं? यथा सु औजस्, अम् औट्सस्, ताभ्यां भिस्, गेभ्यां भ्यस्, गसिभ्यां भ्यस्, गस् ओस् आम्, गी ओस् सु। एते 21 प्रत्ययाः सन्ति। इन्हीं 21 प्रत्ययों से विभक्तियों का निर्माण होता है और विभिन्न शब्दों के रूप चलते हैं। सुबन्ताः इत्युक्ते शब्दाः। शब्दाः कति विधाः भवन्ति? विविधाः। एकं तु अजन्ताः, अच् अन्ताः। अच् इत्युक्ते स्वर, ऐ ऊण रील रेक इ ऊंग ऐ औच। अच् मतलब आ ई उ, रील री ए उ ऐ औ। ये जिन शब्दों के अंत में है ऐसे शब्द अजंत कहलाते हैं। कथम? यथा बालक, अत्र अंतः कः अस्ति? अकारः अ। हरि, इसका अंत क्या है? इकार, हर के पश्चात इकार है, हरि है। फिर साधु, क्या है इसमें अंत क्या है? उ, उकार। कर्त्री, अत्र किमस्ति? ऋकारः, सम्यक्। नदी, अत्र ईकारः, अथवा दीर्घ इकारः। अत्र देवी, धेनु, धेनु तनु, वधु मध्ये दीर्घ उकार। अत्र नाम एवमेव भेदाः भवन्ति। अत्र अजन्त शब्दः, इतोपि विवरणम् अग्रे अस्ति। एतस्य इतोपि भेदः भवति, कथम् अग्रे दर्शयामि। अनन्तरं भवति द्वितीयः भेदः हलन्ताः। हल, हल इत्युक्ते व्यञ्जन। अच स्वर, अचाः स्वराः, हल व्यञ्जनानि न। हल इत्युक्ते हा से लेकर के ला तक। यथा ऐ ऊण रेल रेक ए औ, ऐ ऊण रेल रेक ए ओं ऐ औच। ये 4 सूत्र जो हो गए स्वर के हैं, बाकी 10 सूत्र जो हैं वे व्यंजन हैं। हाँ,
हाय वरट लण यम गणनम झभई घड़दस जब गड़दस कप चटत चटताओ कपय शशर हल। तो हाय से चालू किए थे इसलिए हा, और अंतिम में ला है तो हल। दोनों के बीच के जितने भी वर्ण हैं सब व्यंजन है। तो व्यंजन शब्द जिनके अंत में होते हैं, स्वर होगा तो शब्दांत है ये ना, अचांत स्वरांत है, तो ये हो गए। और व्यंजन अंत वाले शब्द वो दूसरा प्रकार हो गया, यथा राजन। अत्र किमस्ति नकारांत न, अस्य रूपम बालकवत न चलति। नहीं बालकः बालका बल तो इसके कर दें राजा राजौ राजा, तथा न राजा इत्यस्य राजा राजानौ राजानः भिन्नं रूपम। तपस्विन तपस्वी तपस्विनौ तपस्विनः, गुणी गुणिन गुणी गुणिनौ गुणिनः, यशस्विन शक्तिमत शक्तिमत मध्ये तकारांत हलंत न, तकारांत व्यंजन शब्द है, हलंत शब्द है। वाच चकारांत हलंत शब्द है न, स्रज जकारांत हलंत शब्द अस्ति। सरित मध्ये तकारांत हलंत शब्द अस्ति। परिषद विद्युत उपनिषद एते अत्रापि भेदः भवति। पुल्लिंगः पुल्लिंगं स्त्रीलिंगं नपुंसकलिंगं कथम् अग्रे पश्यामः। एतेषां भेदः का अजन्त शब्दानामपि भेदः। अजन्त पुल्लिंग शब्दाः, अजन्त स्त्रीलिंग शब्दाः, अजन्त नपुंसकलिंग शब्दाः। अजन्त पुल्लिंग शब्दाः यथा रामः, बालकः, श्यामः, मोहनः, चषकः, चमसः पुल्लिंग शब्दः एव अस्ति, नपुंसकलिंगे नास्ति। अजन्त स्त्रीलिंग शब्दाः यथा नदी, सीता, गीता, मीता, राधा, दूरवाणी। अजन्त नपुंसकलिंग यथा फलं, पुष्पं, द्वारम् इत्यादिकम्। हलन्त शब्द हलन्ताः शब्दाः व्यञ्जन शब्दाः नाम न, येषामन्ते सन्ति व्यञ्जनान्त शब्दाः, यथा हलन्त पुल्लिंग शब्दाः यथा राजन् न, तर्हि राजन् इत्यस्य पुल्लिंगे भवति, यतः एवमस्ति। हलन्त स्त्रीलिंग शब्दाः हलन्त स्त्रीलिंग शब्दाः यथा उपनिषद, परिषद इत्यादिकं हलन्त स्त्रीलिंग शब्दानां भेदाः सन्ति। अग्रे अस्ति हलन्त नपुंसकलिंग शब्दाः न, पश्यामः। अत्र दत्तमस्ति अजन्त पुल्लिंग शब्दाः के बालक, हरि, साधु, कर्तृ। बालक अकारांत पुल्लिंग शब्दः न, अकारान्तः हरिः इति अस्ति। इकारान्तः पुल्लिंग शब्दः साधु इति उकारांत पुल्लिंग शब्दः। कर्तृ ऋकारांत पुल्लिंग शब्दः। कर्ता अस्य रूपं कर्ता, माता, भ्राता इत्यादिकं रूपं चलति। अजन्त स्त्रीलिंग शब्दः कः, यथा नदी, देवी, सखी, पुत्री, धेनु, तनु, वधू। अजन्त नपुंसकलिंग शब्दाः यथा अक्षि, अस्थि, वारि, मधु, वस्तु, यथा इतोपि फल इत्यादिकमपि नपुंसकलिंग शब्दाः सन्ति अजन्त। हलन्त पुल्लिंग शब्दाः के यथा राजन्, तपस्विन्, गुणिन्, यशस्विन्, शक्तिमान्। हलन्त स्त्रीलिंग शब्दाः वाच, स्रज, सरित, परिषद, विद्युत, उपनिषद इत्यादि। हलन्त नपुंसकलिंग शब्दाः चक्षुष, सद्म, दाम, महत्, धनुष इत्यादि। एते अभवन्। ज्ञातवन्तः सर्वेपि। एतेषां रूपाणि वयं शीघ्रं शनैः शनैः अग्रे पठिष्यामः। अग्रे अस्ति उपपद विभक्तयः। उपपद विभक्तयः किमस्ति, उपपद विभक्ति का अस्ति जानीमः। सर्वप्रथमं तु वयं पश्यामः का अस्ति विभक्तिः। विभक्तिः भवति द्विधा। एकः भेदः अस्ति अत्र कारक विभक्तिः, द्वितीयः भेदः अस्ति उपपद विभक्तिः। सर्वे अत्र ध्यानेन पश्यन्तु। परीक्षायां यदि तत्र विकल्पद्वयं भवति विभक्ति नाम, एकः तु द्विधा भवितुं शक्नोति। एकः यत् सामान्यमस्ति न, यथा कारक विभक्तिः अस्ति, तर्हि कारक विभक्ति स्थाने केवलं विभक्तिः मध्ये नाम विभक्तयः षट्कारकाणि
विभक्तयः सप्त, सप्त विभक्तयः भवन्ति, कारकाणि षट् भवन्ति न। अत्र अस्ति विभक्तिः, तर्हि अत्र कारकविभक्तिः, एकः भेदः कारकविभक्तिः, द्वितीया भवति उपपदविभक्तिः। यत्र कर्ता कर्म करणं संप्रदानम् अपादानम् अधिकरणं च एतान् अधिकृत्य विभक्तिः प्रवर्तते, एतान् स्वीकृत्य या विभक्तिः भवति सा कारकविभक्तिः इत्युच्यते, कारकविभक्तिः कथ्यते। यत्र कर्ता कर्म संप्रदानं करणम् अपादानम् अधिकरणम् एतेषां वार्ता भवति। किन्तु यत्र एतेषां वार्ता न, अपितु पदानां सामीप्यात् कोऽपि पदः भवति यः समीपे भवति, यस्य योगेन विभक्तिः भवति, सः भवति पदः, नाम पदकारणात् उपपद, उप इत्युक्ते समीपार्थे न पद, विभक्तेः समीपं यत् पदमस्ति, विभक्तेः समीपस्थं पदं यदस्ति तस्मात् उच्यते उपपद विभक्ति। यथा परितः, तर्हि अभितः परितः समया निक्षाः प्रतियोगेऽपि एतेषां योगे द्वितीया विभक्तिः भवति। तर्हि किं कारकः, कारकविभक्तिः नास्ति, उपपद विभक्तिः अस्ति। नमः स्वस्ति स्वाहा स्वधा अलम वसक् योगाच्च सह समम साकं सार्धम योगे तृतीया। एते किम के सन्ति? सह है, साकम है, समम है, उभयता नमः रोचते, बिभेति बहिः, पृष्ठतः वामतः दक्षिणतः उपरि अधः स्निह्यति न इत्यादिकम् अस्ति। तर्हि अत्र किम् अस्ति? उपपद विभक्तिः। ज्ञातवन्तः सर्वेपि? जहां पर कारक की बात आएगी, कर्ता कर्म करण संप्रदान अपादान अधिकरण, वहां पर जो विभक्ति प्रवर्तित होगी वह कारक विभक्ति है। जबकि पदों के समीपता से उप होता है समीपार्थे पद, जो पद समीप हो गया है तब वहां पर विभक्ति लग रही है। नमः शब्द है तो नमः कहता है चतुर्थी विभक्ति लगेगी, गणेशाय नमः, कृष्णाय नमः, हरये नमः न, अथवा रोचते अथवा स्वाहा ही करते हैं ना, इंद्राय स्वाहा, वरुणाय स्वाहा, क्यों चतुर्थी लगी है? पद है स्वाहा न, पदमस्ति, तस्य समीपे पदमस्ति स्वाहा, स्वाहा इति पदमस्ति, सः वदति अत्र न विभक्तिः न कारकं नास्ति अत्र, किन्तु अहम् अस्मि, चतुर्थी विभक्तेः तत्र समर्थनं करोमि, चतुर्थी विभक्तिः अत्र भवतु, अतः तत्र भवति चतुर्थी न। एवमेव पुरतः पृष्ठतः वामतः दक्षिणतः उपरि अधः अत्र षष्ठी, स्निह्यति सप्तमी, एते अभवन् भेदाः। अग्रे पश्यामः। परितः योगे द्वितीया, यत् अवशिष्टमस्ति स्लाइड् अस्तु, समापयिष्यामि समयेन। परितः योगे द्वितीया, परितः योगे द्वितीया कथं? यत्र परितः इति भवति तत्र द्वितीया भवति। कथम् इति पश्यामः। मूल शब्दः अस्ति गुड, ठीक? गुडं जानन्ति सर्वे, नाम मिष्टान्नम् अस्ति, मीठा मीठा लगता है ना गुड़, सर्वे जानन्ति प्रायः। ये न जानन्ति चेत् गूगल कुर्वन्तु, आगमिष्यति गुडम्। अनन्तरम् अस्ति पिपीलिका, चीटी, परितः चारों ओर, उभयतः अभितः परितः समया निक्षाः प्रतियोगे सूत्रम् उपपद विभक्ते सूत्रमस्ति। तर्हि यत्र अस्ति परितः पिपीलिकाः सन्ति, वाक्यमस्ति परितः पिपीलिकाः सन्ति। सामान्य हिंदी में पढ़ेंगे तो क्या? गुड़ के चारों ओर चींटियां हैं। हिंद्यां पश्यामः चेत के है तो यहाँ क्या होना चाहिए था? षष्ठी विभक्ति। गुडस्य परितः पिपीलिकाः सन्ति, किन्तु तत्र एवं नास्ति। परितः अस्ति, परितः इति उपपदमस्ति न, पदमस्ति और समीप में है किसके? गुड़ के। गुड़ के विषय में बातचीत चल रही है ना, हम हैं तो इसलिए द्वितीया विभक्ति होगी। अतः अत्र गुडं परितः पिपीलिकाः सन्ति। यान परितः जनाः
सन्ति किं भविष्यति? ज्ञानं परितः जनाः सन्ति। ज्ञानं परितः जनाः सन्ति। सम्यक्। बालिका परितः सख्यः सन्ति। बालिकां बालिकां परितः सख्यः सन्ति। बालिकाम् अत्र बहुवचने नास्ति, बालिकाः नास्ति, यतः बालिकाः न अत्र बालिकां परितः सख्यः सन्ति। भगिनी परितः यन्त्राणि सन्ति। भगिनी परितः यन्त्राणि सन्ति। सम्यक्, शोभनम्, उत्तमम्। अग्रे चलामः। यथा परितः योगे द्वितीया तथैव उभयतः योगे अपि द्वितीया विभक्तिः भवति। नाम परितः जहाँ है चारों ओर, अब कहे नहीं भाई रुको, तिष्ठतु, ना कहते ना रुको जरा सबर करो, तिष्ठतु धैर्यं धरतु, उभयतः योगे अपि द्वितीया भवति, दोनों ओर, ठीक। पश्यामः कथम्। मूल शब्दः अस्ति यत्र मार्ग, मार्ग उभयतः दीपाः भवन्ति। उभयतः आ गया, क्या है? दीपाः भवन्ति, दीप होते हैं अर्थात लाइट्स। कुत्र भवन्ति? दोनों ओर, किसके? मार्ग के दोनों ओर दीपक होते हैं या प्रकाश होता है। तर्हि उभयतः अस्ति यतः अभवत् मार्गम्। ज्ञातवन्तः सर्वेपि? मार्गम् उभयतः दीपाः भवन्ति। मित्र उभयतः मित्राणि भवन्ति। किं भविष्यति? मित्रम् उभयतः मित्राणि भवन्ति। शोभनम्, उत्तमम्। भवन्ति। वाटिका उभयतः भवनानि भवन्ति। किं भविष्यति? वाटिका उभयतः भवनानि भवन्ति। सम्यक्। अंगुली उभयतः अंगुल्यः भवन्ति। अंगुली उभयतः अंगुल्यः भवन्ति। सम्यक्। अग्रे चलामः। सहयोगे तृतीया, समयेन समापनीयमपि अस्ति, अतः सहयोगे तृतीया। जहां पर सह लिखा रहेगा वहां पर तृतीया। सह मतलब साथ में, किसी के साथ जब होंगे, चाहे पुल्लिंग स्त्रीलिंग नपुंसकलिंग हो, वहां पर तृतीया विभक्ति का प्रयोग किया जाएगा। कथम? पश्यामः। प्रथमा विभक्तौ शब्दः यः अस्ति, अनन्तरं मूलशब्दः बालकः अस्ति, तृतीया विभक्ति तस्य बालकेन सः इति, तथैव उपपदमस्ति, क्रिया गच्छति। मूलशब्दः बालक, तो गच्छति, बालक क्या कर रहा है? गच्छति, जा रहा है। अथवा अत्र परिवर्तनम् अस्ति, पिता गच्छति, बालकः न गच्छति, पिता गच्छति, ठीक। पिता गच्छति, तो केन सह गच्छति? प्रश्नः भवति ना, किसी के साथ जा रहे हैं। सह इत्युक्ते साथ, पिता साथ में जाता। किसके साथ जा रहा है? बालकेन, न बालकः बालकेन। मूलशब्दः अस्ति बालक, अस्य तृतीया बालक बालकेन। यथा एकवचने अस्ति अतः एकवचने एव, न बालकः बालकौ बालकाः, बालकं बालकौ बालकान्, बालकेन बालकाभ्यां बालकैः। बालकः भवति चेत् बालकेन, बालकौ बालकाभ्यां। अत्र बालकाः भविष्यन्ति चेत् बालकैः। न चिंतयन्तु, एक पिता की जरूरत थोड़ी है कि एक ही बच्चे हों, कई बच्चे हैं तब तदा पिता बालकैः सह गच्छति। पिता अस्ति अतः गच्छति। चलो अग्रे चलामः। पिता मित्र सह गच्छति। किं भविष्यति? पिता मित्रेण सह गच्छति। अच्छा, क्रीडति अस्ति। पिता मित्र सह क्रीडति। पिता मित्रेण सह क्रीडति। हाँ। पिता बालिका सह पठति। पिता बालिकया सह
सर्वपठति अब अधुना ये प्रथमं स्तरं न पठितवन्तः किञ्चित् समस्या भवितुं शक्नोति। अब वो जो अचानक से आज पढ़ेंगे रूप तृतीया बालकेन मित्रेण बालिकया, ये पठितवन्तः प्रथम स्तरं तेभ्यः समस्या न भवति न, किन्तु ये न पठितवन्तः किञ्चित् समस्या भवितुं शक्नोति, अधिका न, किञ्चिदेव। पठिष्यन्ति चेत् आगमिष्यति शनैः शनैः। पिता भगिनी सह जल्पति, किं भविष्यति? जल्पति। जल्पति इत्युक्ते वार्तालापं करोति। विना योगे अपि तृतीया विभक्तिः भवति। यथा पठितवन्तः सहयोगे, साथ में जा रहे हैं तो उनके बिना भी तो जाएंगे न, तर्हि विना योगे अपि तृतीया विभक्तिः भवति। कथं पश्यामः। देवः अस्ति, देवः अस्ति, अनन्तरम् अत्र अस्ति अलङ्कार। देवः अलङ्कार विना न शोभते। अत्र अस्ति विना, अतः विना योगे तृतीया, तर्हि तृतीया किम्? अलङ्कारम्, अलङ्कारः अलङ्कारेण, तर्हि अलङ्कारेण विना न शोभते। देवः अलङ्कारेण विना न शोभते। देवः मंदिर विना न प्रसीदति, किं भविष्यति? प्रसीदति, प्रसन्न होता है। देवता मंदिर के बिना नहीं प्रसन्न होते हैं। अच्छा, देवः माला विना न राजते। देवः माला विना न राजते, किं भविष्यति? देवता माला के बिना नहीं सुशोभित होते हैं, नहीं अच्छे लगते हैं। चलो, अब इदानीं वयं एकं सुभाषितं पठिष्यामः। अहं कस्यापि नाम स्वीकरिष्यामि, अनन्तरं भवन्तः कोऽपि एकः द्वौ अभ्यासं कुरुतः। सत्यं ब्रूयात् प्रियं ब्रूयात्, न ब्रूयात् सत्यमप्रियं, प्रियं चानानृतं ब्रूयात्, एष धर्मः सनातनः। अत्र एवम् अभवत्। अब अधुना भवत्सु कः वक्तुमिच्छति? हस्तमुत्थापयतु। शिक्षा नायकी वदिष्यति, ततः पूर्वं वयम् एकवारं मिलित्वा अभ्यासं कुर्मः न? सर्वे इदानीं वदन्तु, अभ्यासः भवेत्, अनन्तरं शिक्षाजी वदिष्यति। सत्यं ब्रूयात् प्रियं ब्रूयात्, वदन्तु। न ब्रूयात् सत्यमप्रियम्, मिलित्वा पठन्तु, तदा एव आनन्दः आगमिष्यति, अन्यथा न। प्रियं च नानृतं ब्रूयात्, प्रियं च नानृतं ब्रूयात्, बालकाः अपि पठति। प्रियं च नानृतं ब्रूयात्,
इयं च धर्मः स्यात्। एष धर्मः सनातनः। अब इदानीम् एकां पंक्तिं पूर्णां पठिष्यामः। सत्यं ब्रूयात् प्रियं ब्रूयात् न ब्रूयात् सत्यमप्रियम्। अनावश्यक ध्वनि यदि एकस्यापि आगच्छति चेत् म्यूट् कुर्यात्। राहुल जी, अन्यथा मम ध्वनि भवति, अहं वारं वारं कस्यापि कृते अवसरं न ददामि। मम किञ्चित् इयमस्ति दोषः, अयं दोषः अस्ति मम। एकवारं वदामि, द्विवारं वदामि, पुनः अग्रे करोतु चेत् साक्षात् ब्लॉक् कृत्वा अहं बहिः करोमि, अनन्तरम् आगन्तुं न शक्नोति कोऽपि। अतः यः कोऽपि भवति कक्षायां पठति चेत् ध्यानेन अत्र भवन्तु। अनावश्यक ध्वनिः नागच्छेत्, आगच्छति चेत् न वदन्तु, न म्यूट् कृत्वा एव तिष्ठन्तु। यः वक्तुम् इच्छति अन्या कापि ध्वनिः नागच्छेत्, अनन्तरं वदेत्। चलतु, अस्य अर्थम् अहं वदामि। सत्यं ब्रूयात् नाम सत्यं वक्तव्यं, सत्यं वदनीयं। प्रियं ब्रूयात्, प्रियं मधुरं, मधुरं वक्तव्यं, मधुरं वदनीयं। नाम यत् यश्रुत्वा अन्ये जनाः प्रसन्नाः भवन्ति। न ब्रूयात् सत्यमप्रियं, न ब्रूयात्, कदापि एवं न ब्रूयात् यः सत्यं तु अस्ति किन्तु अप्रियं कस्यापि कृते भवति न। अतः तादृशं न वदनीयं। प्रियम् असत्यं न वदनीयं। प्रियं च नानृतं ब्रूयात्, प्रियमस्ति किन्तु अनृतं न ब्रूयात्। प्रियम् अनृतं च न ब्रूयात्। यत् प्रियमस्ति किन्तु असत्यमस्ति, अनृतम् इत्युक्ते असत्यं, तत् न वक्तव्यं, तद् न वदनीयम्। एषः धर्मः सनातनः। एषः यः अस्माकं धर्मः अस्ति स एव सनातनधर्मः अस्ति। अत्र सर्वे जनाः प्रियं वदन्ति, सत्यं वदन्ति, अप्रियं सत्यं न वदन्ति, प्रियम् असत्यं च न वदन्ति। अयमेव अस्ति सनातनः धर्मः। अस्तु, तर्हि शान्तिमन्त्रम् उक्त्वा विरमामः। यदि तदनन्तरं कस्यापि कोऽपि प्रश्नः अस्ति चेत् वक्तुं शक्नुवन्ति। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखमाप्नुयात्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः। पुनर्मिलामः। नमो नमः। कस्यापि कोऽपि प्रश्नः? महोदय जी, जो आपने स्वागत दी है उसका हिंदी में अनुवाद बता दीजिए। किं वदति? हरि ओम। सर वो बोल रहे हैं हिंदी में अनुवाद बता, हिंदी में अनुवाद पूछ रहे अच्छा, हैं। हिंदी में अनुवाद। सत्यम ब्रूयात, सत्य बोलना चाहिए। पुनः प्रियम ब्रूयात, सत्यम ब्रूयात, प्रियम ब्रूयात, सत्य बोलना चाहिए, प्रियम ब्रूयात, प्रिय बोलना चाहिए, मधुर बोलना चाहिए। सत्यम ब्रूयात, प्रियम ब्रूयात, न ब्रूयात सत्यम अप्रियम। न ब्रूयात नहीं बोलना चाहिए, सत्यम अप्रियम। सत्य है किंतु जो अप्रिय है, किसी को अप्रिय लगने वाला है, ऐसा सत्य नहीं बोलना चाहिए। पुनः प्रियम च नानृतम ब्रूयात, प्रियम अपि अस्ति किंतु अनृतम अस्ति। प्रिय है, अच्छा तो लगता है किंतु झूठ है। किसी को ऐसा प्रशंसा, आजकल के उसमें कहें प्रशंसा किसी की कर रहे हैं ना, तो प्रशंसा में क्या करते हैं, झूठ बोलने का सहारा लिया जाता है। किसी चाटुकारिता करनी है, बढ़ा चढ़ा के बोलना है, तब फिर उसमें सब कुछ सत्य नहीं रहेगा ना। मधुरम अस्ति किंतु असत्यम अस्ति, तो तादृशम अपि न वक्तव्यम, ऐसा भी नहीं बोलना चाहिए। एषः धर्मः सनातनः, ऐसा हमारा सनातन धर्म है न। तर्हि विरमामः।